येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः समश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। First, today, those who have memorized, I will ask them, then I will come to others. Those who have memorized, kindly raise your hands. ये केऽपि कण्ठस्थीकृतवन्तः? No one here has memorized, is it? Is there anyone who has memorized? Akila Bhagini, how much have you memorized? नमस्ते महोदय, प्रथमपादं कण्ठस्थीकृतवती, द्वितीयपादं 120 सूत्रास् कण्ठस्थीकृतवती. Others, Narayana, Shri Kriti. राम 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 महोदय, अहम् आगतवती, ते नास्ति, क्षम्यताम्. अस्तु. श्रीविद्या अस्ति वा? Shrividya, you can unmute. How much have you memorized? Sir, your volume is very feeble. How many you have memorized is what you asked, if I heard you right. Yes. I asked how much have you memorized. I'm not sure that she memorized it. I told her not to raise hand, but she says she will try. Okay, but how much has she memorized? I've memorized up till some point of 100, 120 in fourth pada. Okay. 1 and 2. Adi kekala sir, fourth padala how many have you memorized? Fourth pada 120 or 100. Okay, but my question was actually overall. First and second pada you have memorized completed. Yes. Third pada? Third pada I was not able to catch up so much. I'm able to do up till some point of 140, 150. Anyone else who is there who has memorized? I think Muttulakshmi Bhagini has not joined. Others? Okay. Okay. But then I will ask Akila Bhagini. Then I will come to Srividya. Akila Bhagini. महोदय. First pada and second pada 100 sutras, right? 120 sutras. 120. Okay. You can start, Bhagini. I will ask in between. अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः न्याप्रातिपदिकात् सौजसमुच्छष्टाभ्यां भस्मेभ्यां भस्मसिभ्यां भस्मसो साम्यो सुप स्त्रियाम् अजाद्यतष्टाप ऋण्येभ्यो ङीप उगितश्च मनोरच पादोन्यतरस्यां टावृचि नषत्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः बुभाभ्यामन्यतरस्याम् अनुपसर्जनात्
टिड्ढाणिं द्वयसजदघ्निं मात्र च तयपठक्ठिं कैं परपः पंगोश्च पंगोश्च ऊरूतरपदादौ पम्ये संहित शफलक्षणवामादेश्च कद्रुकमण्डल्वोश्छन्दसि संज्ञायां शार्ङ्गरवाद्यञ्योङीन् यञश्चाप आवट्याच्च तद्धिताः न्यूनस्तिः अणियोरनार्षयोर्गुरूपोतमयोष्यङ्गोत्रे गोत्रावयवात् प्रौढ्यादिभ्यश्च दैवयज्ञशौचिवृक्षि सात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् तस्यापत्यम् एको गोत्रे गोत्राद्युन्यस्त्रियाम् अत इं बाह्वादिभ्यश्च सुधातुरकञ्च गोत्रे कुञ्जादिभ्यस्फिं नडादिभ्यः फक हरितादिभ्योऽन्यः यङियोश्च शरद्वच्छुनकदर्भाद् भृगुवत्साग्रायणेषु द्रोणपर्वतजीवन्तादन्यतरस्याम् अनृष्यानन्तर्येभिदादिभ्यों गर्गादिभ्यो यं मधुबभ्रगोर्ब्राह्मण स्वसुष्ठः भ्रातुर्यच्च व्यंसपत्ने सम्यक् वा महोदय? पुनः स्वसुष्ठः स्वसुष्ठः भ्रातुर्यच्च व्यंसपत्ने भ्रातुर्व्यच्च व्यंसपत्ने भ्रातुर्यच्च व्यंसपत्ने रेवत्यादिभ्यष्ठक गोत्रस्त्रियाः कुत्सनेन च वृद्धाट्टक सौवीरेषु बहुलं ठेष्ठ च फाण्टाहृतिमिमताभ्यान्नभिञौ पूर्वादिभ्योऽन्यः सेनान्तलक्षणकारिभ्यश्च संहितशफलक्षणवामादेश्च कद्रुकमण्डल्वोश्छन्दसि कुरुनादिभ्यः कुरुनाद् संहित सफलक्षण क्षम्यतां कुरुनादिभ्यश्च 151 फाण्टाहृतिमिमताभ्यान्नभिञौ पूर्वादिभ्योऽन्यः सेनान्तलक्षणकारिभ्यश्च नैव भगिनि कुरुनादिभ्योऽन्यः 151 भवान् पृच्छति वा कुरुनादिभ्योऽन्यः इति? ततः वदतु इति। कुरुनादिभ्योऽन्यः साल्वावयव प्रत्यग्रथ कलकूटाश्मकादिं ते तद्राजाः कम्बोजाल्लुक स्त्रियामवन्तिकुन्तिकुरुभ्यश्च अतश्च नप्राच्य भर्गादियौधेयादिभ्यः ञाप्द्विगोषिद्गौरादि वाहो दैवयज्ञि द्व्यचो महाकुलान् मनोजातावष्टादश इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः अथ द्वितीय in what is it? Second pada, how many have you memorized? 121 महोदय 121. Okay. You can continue. अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः तेन रक्तं रागात् लाक्षारोचनाशकलकर्दमाठक नक्षत्रेण युक्तः कालः उपविशेषे संज्ञायां श्रवणाश्वत्थाभ्यां द्वन्द्वार्थः दृष्टं साम कलेर्ढक वामदेवाड्यड्यौ परिवृतो रथः पाण्डुकम्बलादिनिः द्वैपवैयाधि महाराज प्रोष्ठपदाठिं पितृव्यमातुलमातामहपितामहाः तस्य समूहः भिक्षादिभ्योन् गोत्रोक्षोष्ट्रोरभ्रराजराजन्यराजपुत्रवत्समनुष्याजाद्विं केदाराद्यञ्च ठिङ्कवचिनश्च ब्राह्मणमाणववाडवाद्यन् अनुदात्तादेरैं खण्डिकादिभ्यश्च चरणेभ्यो धर्मवत् अचित्तहस्तिधेनोष्ठक
केशाश्वाभ्यां यङ्क्षावन्यतरस्यां पाशादिभ्यो यः खलगो रथात् इनित्रकट्यचश्च विषयो देशे राजन्यादिभ्यो विङ् भौरिक्याद्येषु कार्यादिभ्यो विधल्भक्तलौ सोऽस्यादिरिति छन्दसः प्रगाथेषु सोऽस्यादिरिति छन्दसः प्रगाथेषु अवृद्धा Okay, I will ask Rajanyadibhyo Vuny. राजन्यादिभ्यो विङ् भौरिक्याद्येषु कार्यादिभ्यो विधल्भक्तलौ सोऽस्यादिरिति छन्दसः प्रगाथेषु Avyayat. अव्ययात्यप ऐषमो ह्यश्वसोऽन्यतरस्यां तीररूप्योत्तरपदादन्यौ दिक्पूर्वपदादसंज्ञायाङ्यः मद्रेभ्योऽङ् उदीच्य ग्रामाच्च बह्वचोन्तो दात्तात् प्रस्थोत्तरपदपलद्यादिकोपधादन् कण्वादिभ्यो गोत्रे इञश्च नद्यचः प्राच्य भरतेषु वृद्धाच्छः काश्य You can practice and tell next. अस्तु महोदय धन्यवादः सम्यक् उक्तं well chanted memorized धन्यवादः महोदय धन्यवादः श्रीविद्या Ram Ram Ram. Ram. Can you tell from 4.2? Okay. Tena raktam Avyayat. ragat. Avyayat. Am I audible? Yes. Avyayat. Okay. Avyayatyap. Avyayatyap. Aishamo ह्यश्वसोऽन्यतरस्यां तीररूप्योत्तरपदादन्यौ दिक्पूर्वपदादसंज्ञायान्यः मद्रेभ्योऽन्य उदीच्य ग्रामाच्च बह्वचोन्तो दात्तात् उदीच्य ग्रामाच्च बह्वचोन्तो दात्तात् प्रस्थोत्तरपदादन् Again, prasthottara. Prasthottarapada paladyadi upadhadan. प्रस्थोत्तरपदपल व्याधिकोपधादन् must be I should practice. Can you ask in 4-4 please? Okay, 4-3. 4-3 not much. I was not able to catch up. Okay, I'll just ask one. We'll see. Amavasyayava. अमावास्यायावा अच सिन्ध्वपकराभ्याङ्कन् अणन्यौ च श्रविष्ठा फल्गुन्यनुराधा स्वाति
तिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् स्थानान्त गोशाल खरशालाच्च वत्सशालाभिजिदश्वयुच्छतभिषजो वा नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुशलाः प्रायभवः उपजानूपकर्णोपनिवेष्टक सम्भूते कोशाढ्यन्य कालात् साधु पुष्प्यत्पच्यमानेषु उक्ते च आश्वयुज्यामुञ्य ग्रीष्मवसन्तादन्यतरस्यां देयमृणे Okay, I will ask for कला fourth. You can start from the first sutra. I will ask in between. प्राग्वहतेष्ठक तेन दीव्यति खनति जयति जितं संस्कृतं निर्वृत्ते निर्वृत्ते क्षद्यूतादिभ्यः क्त्रेर्मं नित्यम् अपमित्यया गर्ह्यम् प्रयच्छति गर्ह्यम् उसीददशैकादशाष्ठौ उञ्छति रक्षति शब्ददद्दुरङ्करोति पक्षिमत्स्य मृगान् हन्ति परिपन्थं च तिष्ठति माथोत्तरपदव्यनुपदं धावति आक्रन्दार्थं च पदोत्तरपदं गृह्णाति प्रतिकण्ठार्थललामञ्च शलालुलो शलालुनोऽन्यतरस्यां शिल्पं मड्डुकझर्झरादणन्यतरस्यां प्रहरणं परश्वधाढ्ढं च शक्त्यष्ट्योरीकक अस्ति नास्ति दिष्टं मतिः शीलं छत्रादिभ्यो नः कर्माध्ययने वृत्तं बह्वच पूर्वपदार्थच हितं भक्षाः तदस्मै दीयते नियुक्तं श्राणाः वशङ्गतः पदमस्मिन् दृश्यं मूलमस्या बर्हि संज्ञायान् धेनुष्या गृहपतिना संयुक्तेऽन्यः नौवयो धर्मविषमूलमूलसीतातुलाभ्यस्तार्य तुल्यप्राप्यवध्यानां यसमसमितसंमितेषु धर्मपथ्यर्थन्यायादनपेते छन्दसो निर्मिते उरसोऽञ्च हृदयस्य प्रियः बन्धने तर्षौ मतजनहल स्रोतसो विभाषाड्यड्यौ सगर्भसयूथसनुताद्बुन्तुग्राद्घन् अग्राद्यत् ध्यक्षौ च समुद्राभ्याद्घः बर्हिषि दत्तं दूतस्य भागकर्मणि रक्षो यातूनां हननि रेवती जगति हविष्याभ्यः प्रशस्त्ये असुरस्य स्वं मायायामण तद्वानासामुपधानो मन्त्र इतीष्टकासु लुप्तमतोः मधोः. I was not there. Ashwimanan. Okay, then enough. Dhanyawad. Ram. Well recited. Dhanyawad. Okay, now is there anyone who was memorized either a pada or complete adhyaya? Okay. Now then we will have the practice session. Just those who would like to chant, kindly raise your hand.
Sampurnam Bhagini, have you chanted from the first sutra? Or I think we will just practice the 81 from 81 onwards because we've already practiced from starting maybe 3 times or 4 times. Fourth pada 20 up to 20 chanted Magadaya. Okay, then you can chant from 80, 81. Astu. Ekam kshanam. Screen दृश्यते वा? न महोदय इदानीं दृश्यते. You can start from this. एकनिमिषं महोदय. 81 ओके. हल सीराटक संज्ञायां जन्याक विद्यति यदनुषा धनगणं लब्धा अन्नान्नः वंशं गतः पदमस्मिन् दृश्यं. किञ्चित् अग्रे गच्छतु महोदय, क्षम्यताम्. महोदय अग्रे सारितं भगिनि. अस्तु. मूलमस्या बर्हि संज्ञायां धेनुष्या गृहपतिना संयुक्ते न्ययः नवयोधर्मवीश मूलसीतातुलाभ्यस्तार्य तुल्य प्राप्य वद्यानां य सम्मितेषु धर्मपत्यर्थन्या यादनपेते छन्दसो निर्मिते उरसोञ्च हृदयस्य प्रियः बन्धने चर्षौ मतजनहलात् करणजल्प कर्पेषु तत्र साधुः प्रदिजनादिभ्यः खन्ये. किञ्चित् अग्रे गच्छतु महोदय. भक्तान्नः परिषतो. धन्यवादः महोदय. Next, Hetal Bhatt. नमो नमः. नमस्कारः. परिषदोऽन्यः कथादिभ्यष्ठक गुणादिभ्यष्ठै पथ्यतिथि वसति स्वपतेर्ढै सभायायः दश्छन्दसि समानतीर्थे वासी समानोदरे शयित ओचोदात्तः सोदरात्यः भवे छन्दसि पाथो नदीभ्यां द्यण वेशन्त हिमवदभ्यान्मण स्रोतसो विपाषाढ्यड्डयो सगर्भसयूथ सनुताद्यन तुगाद्रगन अग्राद्यत गच्छो च समुद्राभ्राद्गः बहिर्षि दत्तं दूतस्य भागकर्मणि रक्षो यातूनां हननि रेवती जगति हविष्याभ्यः प्रशस्ये असुरस्य स्वं मायायामण तत्त्वानासामुपधानो मन्त्र इतिष्टकासु लुक्च मतोः अश्विमानन् वयस्य. धन्यवादः. धन्यवादः. भरणेश्वरी 121. नमस्ते महोदय. नमस्ते. रक्षो यातूनां हननि रेवती जहति हविष्याभ्य
प्रशस्ये असुरस्य स्वं मायायामन् तदत्वानासामुपादानो मन्त्र इतिष्टकासु लुक्च मतोः अश्विमानन् वयस्यासु मूर्धनो मधुप मत्वर्ते मासतन्वोः मधोर्ण्यश्च ओजसो हनि यत्कौ वेषो यश बहात्यल् कच पूर्वः कृतमिनयौ च अधिबः संस्कृतं सहस्रेण संमितौ कः मतौ च सोममर्हति यः मये च मतोः वासो समूहे च नक्षत्रादः सर्वदेवातातिल् शिवशमरिष्टस्य करे भावे च प्राह्वहरतेरपमित्यदमंषि धर्मशीलं हलपरिषतो रक्षो नक्षत्राच्चत्वारि इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। धन्यवादः। सुब्बराव महोदय। नमस्कार महोदय। नमस्कार। From 81. Yes. अरसीराट्टक संज्ञायां जन्याः विद्यत्यधनुषा धनगणं लब्धा अन्नान्नः वशं गतः पदमस्मिन् दृश्यं मोलमस्या बर्हिः स्क्रीन थोड़ा ऊपर मोलमस्या बर्हिः संज्ञायां धेनुष्या गृहपतिना संयुक्तेऽन्यः नवयो धर्म विषमूल सीता तुलाभ्यस्तार्य तुल्य प्राप्य वद्या नाभ्य समसमिति संमितेषु न्यायादनपेते छन्दसो निर्मिते वरसोञ्च हृदयस्य प्रियः बन्धने चर्षो मतजनहलात् करणजल्पकर्षेषु तत्र साधुः प्रतिजनादिभ्यः कैकन् भक्तान्नः। धन्यवाद। स्क्रीन ऊपर। धन्यवाद। नमस्कार सर। राघवेंद्र महोदय। नमस्ते महोदय। नमस्ते। परिषदोऽन्यः कथादिभ्यष्टक गुडादिभ्यष्टं पथ्यतिथि वसति स्वपतेऽर्थं सभायायः ढश्छन्दसि समानतीर्थे वासी समानोदरे शयित ओचोदात्तः सोदराद्यः भवेच्छन्दसि पाथो नदीभ्याण्ड्यन् वेशन्त हिमवद्भ्यामण स्रोतसो विभाषाड्यड्यौ सगर्भसयूतसनुताद्यन् तुग्राद्घन् अग्राद्यत् घच्छौ च समुद्राभ्राद्घः बर्हिषि दत्तं दूतस्य भागकर्मणि रक्षो यातूनां हननि रेवती जगति हविष्याभ्यः प्रशस्ये असुरस्य स्वं मायायामण तद्वानासामुपधानो मंत्र इतीष्टकासु अश्विमानन अलं महोदय। धन्यवाद।
धन्यवाद. त्रिपुरा सुंदरी भगिनी 121. हरि ओम महोदय. रक्षो यातूनां हननी रेवति जगति हविष्याभ्य प्रशस्ये असुरस्य स्वं मायायामण तद्वानासामुपधानो आसुल्लुक् च मतोः अश्विमानन् वयस्यासु मूर्धनो मथे मासतन्वोः मघोर्न्य च ओजसोहनि यत्खौ वेशो यश आधेर्भगाद् यल्ख च पूर्वैः कृतमिन यौ च अधिभिः संस्कृतं सहस्रेण संमितौघः मतौ सोममहर्ति यः मये च मघोः वसोः समूहे च नक्षत्राद्गः सर्वदेवतातिल् शिवशमिरिष्टस्य करे भावे च प्राग्वहतेर अपमित्य धर्मं शीलं हल परिषदो रक्षो नक्षत्र च चत्वारि इति सूत्रपाठे चतुर्थाध्यायस्य चतुर्थपादः. सम्यक्तं. धन्यवादः. धन्यवाद महोदय. Anyone else would like to chant? Kindly raise your hand. If there is no one, we will end the class today. Bharati Bhagini. आं महोदय. कुतः 81 एकाशीतितः. अस्तु महोदय. फलशीर्षक संज्ञायां जिन्याः विद्यत्य धनुषा धनगणं लब्धा अन्नान्नः वशं गतः पदमस्मिन् दृश्यं मूलमस्या बर्हि संज्ञायां धेनुष्या गृहपतिना संयुक्ते यः नवयो धर्मविषमूलमूलसीता तुलाभ्यस्तार्य तुल्यप्राप्यवध्यानाम्य समसमितसम्मितेषु धर्मपथ्यर्थन्यायादनपेते छन्दसो निर्मिते पुरसोऽञ्च हृदयस्य प्रियः बन्धने चर्षौ मतजनफलात् कर्णजल्पकर्षेषु तत्र साधुः प्रतिजनादिभ्यः खै भक्तान्नः परिषदोऽन्यः कथादिभ्यष्ठक् गुणादिभ्यष्ठै पथ्यतिथि वसति स्वपतेर्ठै सभाया यः ढश्छन्दसि समानतीर्थे वासी समानोदरे शीत ओचोदात्तः सोदराद्यः. धन्यवादः. धन्यवादः. लंका सूर्य भगिनी. नमस्ते महोदय. नमस्ते. भक्तान्नः परिषदोऽन्यः कथादिभ्यष्टक् गुणादिभ्यष्टै पथ्यति वसति स्वपतेर्ढै सभाया यः ढश्छन्दसि समानतीर्थे वासी समानोदरे शयितवोचोदात्तः सोदराज्यः भवेच्छन्दसि पदो नदीभ्यां ध्यन् वेशन्त हिमवद्यामन्. किञ्चित् ऊपर करोतु. स्रोतसो विभाषाढ्यौ सगर्भसयूधसनुताज्यन् तुग्राद्घन् अग्राज्यत् गच्छौ च समुद्राभ्राद्गः बर्हिः दत्तं दोतस्य भागकर्मणि
रक्षो यतूनां हनने रेवती जगति हविष्याभ्य प्रशस्ये असुरस्य स्वं मायायामन् तद्वानासामुपधानो मंत्र इतिष्टकासु लुप्तमतोः अश्विमाणं वयस्यासु धन्यवादः महोदय. धन्यवाद. सुबलक्ष्मी. नमस्कारः आचार्य. दूतस्य भागकर्मणि रक्षो यातूनां हननि रेवती जगति हविष्याभ्यः प्रशस्ये असुरस्य स्वं मायाया मण् तद्वानासामुपधानो मंत्र इतीष्टकासु लुप्तमतोः अश्विमानन् वयस्यासु मूर्ध्नो मतुप् मत्वर्थे मासतन्वोः ओजसो हनियत्खौ वेशो यश आदेर्भगाद्यल् खच पूर्वैः कृतमिनयौ च अद्भिः संस्कृतं सहस्रेण संमितौ घः मतौ च सोममर्हति यः मये च मधोः वसोः समूहे च नक्षत्राद्गः सर्वदेवात् तातिल् शिवशमरिष्टस्य करे भावे च प्राग्वहतेरपमित्य धर्मं शीलं हल परिषदो रक्षो नक्षत्राच् चत्वारि इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः. धन्यवादः. धन्यवादः महोदय. Padmavati Bhagini. From where would you like to chant? I want chant from चतुर्ध्याय प्रथमतः पठामि किञ्चित्. तत्र न पठितवती पूर्वं. चतुर्थाध्याय प्रथमसूत्रात्. प्रथमपादस्य. नास्ति न चतुर्थाध्याये चतुर्थपादः वा प्रथमपादः? चतुर्थपादस्य प्रथमतः पादस्य चतुर्थः. अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः. प्राग्वहतेष्टक् तेन दीव्यति खनति जयति जितं संस्कृतं कुलात्तकोपधादन् तरति गोपुच्छाट्ठै नौद्यचष्टन् चरति आकर्षाष्ठल् पर्पादिभ्यष्टन् स्वगाधै च वेतनादिभ्यो जीवति स्वगणाठै च वेतनादिभ्यो जीवति वस्नक्रयविक्रयार्थन् आयुधाच्च च हरत्युस्सङ्गादिभ्यः वस्त्रादिभ्यष्ठन् विभाषा विविध विवधात् अन्कुटिलिकायाः निवृत्ते क्षद्यूतादिभ्यः त्रैर्मं नित्यम् अपमित्य याचिताभ्यं कक्कनौ संसृष्टे चूर्णादिनिः. धन्यवादः. Anyone else would like to chant? अन्यः कोऽपि अस्ति वा? Anyone else would like to chant? Kindly raise your hand. Sonia, from where would you like to chant? You tell me, Mahodaya. I'm reading. You can tell from 121.
दूतस्य भागकर्मणि रक्षो यातूनां हननि रेवती जगति हविष्याभ्यः प्रशस्ये असुरस्य स्वं मायायामन् तद्वानासामुपथानो मत्र इत्तीष्टकासु लुक्चमतोः अश्विमानन् वयस्यासु मूर्ध्नो मधुप् मत्वर्थे मासतन्वोः मथोर्न्यच ओजसो हनियत्खौ वेशो यश आदिर्भगाद्यल् खच पूर्वैः कृतमिनयौ च अद्भिः संस्कृतं सहस्रेण संमितौघः मतौ च सोममहर्ति यः मये च मथोः वसोः समूहे च नक्षत्राद्खः सर्वदेवात् तालिल् सर्वदेवात् सर्वदेवात्तातिल् शिवसमरिष्टस्य करे भवे च प्राग्वहतेरम अपमित्यधर्मं शीलहलपरिषदो रक्षो नक्षत्राद् चत्वारि इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। With this, we will end today's class. Tomorrow's class will be the last class for this course. So we will have more practice. So then later we have other courses starting. So we will announce tomorrow. सर्वेभ्यः धन्यवादाः. लोकाः समस्ताः सुखिनो भवन्तु. धन्यवादः. राम राम. धन्यवादः.